वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच। यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते। तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकम् सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं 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 हं लं क्षः पातु मूलं पादौ त्रयीतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तान् जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः
सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात्। ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः। सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा। द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो। रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात्। अं अं आं विवीं महामयभयं मां पातु मार्तण्डको। मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान्। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं। महारोगभयघ्नं च पापघ्नं मन्मुखोदितं। गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती। अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी। कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं। सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति। राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत्। कण्ठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी। शिरःस्था गुटिका दिव्या राकलोकवशङ्करी। भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। कण्ठे साधारयेन्नित्यं बहुपुत्रा प्रजायते। यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी। महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती। तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः। त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत्। अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम्। शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे। महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः। निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं। लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः। भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये। इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम्। श्रीभैरव उवाच। यो देवदेवो भगवान् भास्करो महसां निधिः। गायत्रीनायको भास्वान् सवितेति प्रगीयते। तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं। सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं। सर्वपापापहं देवी दुःखदारिद्र्यनाशनं। महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं। सर्वशत्रुसमूहघ्नं सङ्ग्रामे विजयप्रदं। सर्वतेजोमयं सर्वदेवदानवपूजितं। रणे राजभये घोरे सर्वोपद्रवनाशनं। मातृकावेष्टितं वर्म भैरवानननिर्गतं। ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं। धारणादस्य देवेशी ब्रह्मालोकपितामहः।
विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति। शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः। ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः। मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमम्। यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी। स राजवल्लभो लोके तेजस्वी वैरिमर्दनः। बहुनोक्तेन किं देवी कवचस्यास्य धारणात्। इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा। परत्र परमा मुक्तिर्देवानामपि दुर्लभा। कवचस्यास्य देवेशि मूलविद्यामयस्य च। वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः। गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः। मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी। सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः। ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः। ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः। ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः। ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः। कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः। चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः। टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः। तं थं दं धं गलं पातु नं नारायणवल्लभः। पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः। यं रं लं वं भुजौ पातु मूलं सकनायकः। शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः। लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः। गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः। अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः। ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः। कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु। टं ठं डं ढं तं थं दं धं जानुभस्वान्ममावतु। पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः। शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः। गं यं णं नं मे पातु सविता सकलं वपुः। सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु। बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां। पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः। उत्तरे मां तमः पायादैशान्यां मां शिखी तथा। ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः। प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः। सायं वेदप्रियः पातु निशीथे विस्फुरापतिः। सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात्। ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः। सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात्। पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा। द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद्भास्करो। रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात्। अं अं आं विवीं महामयभयं मां पातु मार्तण्डको।
मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान्। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी
सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः। ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः। ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः। ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः। ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः। कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः। चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः। टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः। तं थं दं धं गलं पातु नं नारायणवल्लभः। पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः। यं रं लं वं भुजौ पातु मूलं सकनायकः। शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः। लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः। गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः। अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः। ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः। कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु। टं ठं डं ढं तं थं दं धं जानुभा-स्वान्ममावतु। पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः। शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः। गं यं णं नं मे पातु सविता सकलं वपुः। सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु। बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां। पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः। उत्तरे मां तमः पायादैशान्यां मां शिखी तथा। ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः। प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः। सायं वेदप्रियः पातु निशीथे विस्फुरापतिः। सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोऽवतान्मां भयात्। ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः। सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात्। पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा। द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो। रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात्। अं अं आं विवीं महामयभयं मां पातु मार्तण्डको। मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान्। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं। सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं। महारोगभयघ्नं च पापघ्नं मन्मुखोदितं। गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती। अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी। कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं। सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति। राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत्। कण्ठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी।
शिरःस्था गुटिका दिव्या राकलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचम् श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं सङ्ग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः
लं क्षः कुक्षिसं सदा पातु ग्रहाथो दिनेश्वरः। गं ञं णं नं मं मे पातु पृष्ठं दिवसनायकः। अं आं इं ईं उं ऊं ऋं ह्रीं नाभिं पातु तमोपहः। लृं लृं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः। कं खं गं घं चं छं झं झं कटिं भानुर्ममावतु। टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु। पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः। शं सं सं हं लं क्षः पातु मूलं पादौ त्रयीतनुः। गं ञं णं नं मे पातु सविता सकलं वपुः। सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु। बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां। पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः। उत्तरे मां तमः पायादैशान्यां मां शिखी तथा। ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः। प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः। सायं वेदप्रियः पातु निशीथे विस्फुरापतिः। सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात्। ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः। सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात्। पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा। द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो। रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात्। अं अं आं विवीं महामयभयं मां पातु मार्तण्डको। मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान्। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधम्। सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं। महारोगभयघ्नं च पापघ्नं मन्मुखोदितं। गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती। अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी। कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं। सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति। राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत्। कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी। शिरःस्था गुटिका दिव्या राकलोकवशङ्करी। भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। कंठे साधारयेन्नित्यं बहुपुत्रा प्रजायते। यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी। महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती। तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः। त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं। तस्य सद्यो महादेवी सविता वरदो भवेत्। अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयीतनुं। तस्य पूजार्जितं पुण्यं जन्मकोटिसुनिष्फलम्। शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे। महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः। निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरम्।
लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः। भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम्। वज्रपञ्जराख्य सूर्यकवचम्। श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्रीनायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकम् सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां
पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात् ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोवतात् सर्वतः सह शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं सङ्ग्रामे विजयप्रदं
सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिसं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं सं सं हं लं क्षः पातु मूलं पादौ त्रैतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात् ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोवतात् सर्वतः सह शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा
द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा
कवचस्यास्य देवेशि मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात् ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोवतात् सर्वतः सह शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं
सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरम् लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचम् श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः
तं थं दं धं गलं पातु नं नारायणवल्लभः। पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः। यं रं लं वं भुजौ पातु मूलं सकनायकः। शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः। लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः। गं ञं णं नं मं मे पातु पृष्ठं दिवसनायकः। अं आं इं ईं उं ऊं ऋं ह्रीं नाभिं पातु तमोपहः। लृं लृं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः। कं खं गं घं चं छं झं झं कटिं भानुर्ममावतु। टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु। पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः। शं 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 हं लं क्षः पातु मूलं पादौ त्रयीतनुः। गं ञं णं नं मे पातु सविता सकलं वपुः। सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु। बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां। पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः। उत्तरे मां तमः पायादैशान्यां मां शिखी तथा। ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः। प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः। सायं वेदप्रियः पातु निशीथे विस्फुरापतिः। सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात्। ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः। सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात्। पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा। द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो। रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात्। अं अं आं विवीं महामयभयं मां पातु मार्तण्डको। मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान्। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधम्। सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं। महारोगभयघ्नं च पापघ्नं मन्मुखोदितं। गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती। अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी। कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं। सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति। राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत्। कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी। शिरःस्था गुटिका दिव्या राकलोकवशङ्करी। भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। कंठे साधारयेन्नित्यं बहुपुत्रा प्रजायते। यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी। महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती। तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः। त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं। तस्य सद्यो महादेवी सविता वरदो भवेत्। अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयीतनुं।
तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरम् लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम्। वज्रपञ्जराख्य सूर्यकवचम्। श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकम् सर्वपापापहं देवी दुःखदारिद्र्यनाशनम् महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः
शं सं सं हं लं क्षः पातु मूलं पादौ त्रयीतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात् ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोवतात् सर्वतः सह शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिसुनिष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं
सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकम् सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात्
ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोऽवतात् सर्वतः सः शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद्भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणम् वज्रपञ्जराख्य सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघ्नं सङ्ग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जियोष्यति शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशः शशीदेवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म शवितुः सारमुत्तमं
यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशि मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ल्रीं ल्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः कं खं गं घं पातु गण्डौ शूं शूरः सुरपूजितः चं छं जं झं च नासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायाद्यं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं भं मम स्कन्धौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कुक्षिशं सदा पातु ग्रहाथो दिनेश्वरः गं यं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं उं ऊं ह्रीं ह्रीं नाभिं पातु तमोपहः ल्रीं ल्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याद्ग्रहेश्वरः कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु टं ठं डं ढं तं थं दं धं जानुभास्वान्ममावतु पं फं बं भं यं रं लं वं जङ्घे मे आव्याद्दिभाकरः शं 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 हं लं क्षः पातु मूलं पादौ त्रैतनुः गं यं णं नं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमो अग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायादैशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ उ ॐ ह स म यः सूरोवतान्मां भयात् ह्रां ह्रीं ह्रूं हः हसौ हस हसौ हंसोवतात् सर्वतः सह शः शः सससा नृपाद्वनचराच्चौराद्रणात् सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौः सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भां भैर्भयाद् भास्करो रां ह्रीं रूं रुरुरूं रविज्वरभयात् कुष्ठाच्च शूलामयात् अं अं आं विवीं महामयभयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान् इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यञ्च मातृकामन्त्रवेष्टितं महारोगभयघ्नं च पापघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे
लिखित्वा रविवारे तु तिस्येवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्डेन भूर्जत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामानावेष्टयेद्गुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे रणेर्पूञ्जयेद्देवी वादे सदसि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरःस्था गुटिका दिव्या राकलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेद्यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलम् शतावर्तं पठेद्वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्य सूर्यकवचनिरूपणं जय जय श्री सूर्यार्पणमस्तु। आज अचला सप्तमी दिन भौमवार सूर्य भगवान का यह वज्र पंजराख्य कवच का पाठ श्रवण करने से सभी प्रकार के रोग संकट शत्रु बाधा दूर होती है। इस दिव्य कवच पाठ के 11 पाठ श्रवण करने से कामना संपूर्ण होती है। और यदि आपको वीडियो अच्छा लगा हो तो लाइक करें, वीडियो शेयर करें और साथ में चैनल सब्सक्राइब करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। मिलते हैं अगले वीडियो में। हर हर महादेव।